सदा वसन्तं हृदयारविन्दे भावो भवामि सहितो नमामि हस्ते कुलङ्गं गिरिमाध्यरङ्गं शृङ्गारिताङ्गं गिरिदानुसङ्गं मोदेन्दुरङ्गं मथानाथभङ्गं श्रीशैललिङ्गं शिरसा नमामि गुणातीतकान्तं परब्रह्म शान्तं सुविद्याधिदेवं भवारण्यदाहम् उमानाथमीशं स्वयं ज्योतिर्लिङ्गं नमामीष्टलिङ्गं महामंगल आनंदाः राजदीपंगरशयानंदं शुद्ध आचमनीयं समर्पयामि। जगदाम्बा विष्णुभावनि मात की, जगदाम्बा विष्णुभावनि मात की, गंगा प्रवराम्बा समेत मल्लिकार्जुन भगवान की, जगद्गुरु पंचाचार्य भगवान की, बसवेश्वर भगवान की, जय मंगलम जय नमः पार्वती पदज शिव हर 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 महादेव हर। ओम अथाः मंत्र पुष्पं जातवेदसे सुनभावसो मम राजे यतो निदहाति वेदः सनः परशदति दुर्गानि विश्वा नागे वसन्तो दुरितात्यग्निः त्वामग्निवर्णां तपसात्वलन्तीं वैरोचनीं कर्मफले जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति दुर्गानि विश्वा प्रोष्ठपृथ्वी बहुलान ऊर्वे भवातो गाय तनयानि संयोः विश्वानिनो दुर्गः जातवेदस्सिन्नो ननाव त्रिदादिवर्षे अग्ने त्रिवन्मनसा गृणानो स्मागं भोद्यमिता जनूनां प्रथनाचितगोधमानमुग्रवर्तिगो अधेमपरमा सरस्ताय सरःपरशतदुर्गानि विश्वा क्षामद्देवो अतिदुरितात्यग्निः प्रत्योषिकमेघ्योध्वरे सदास्तहोदा नम्यत्सुप्सि स्वाञ्जाग्रे धनमं विप्रय स्वासुभ्यन्दतो भगवान् विश्वा गोविन्दश्चमयजोषिकन्दवेन्द्रविष्णो तनुसंतनेम नागस्य पुष्टविशंवशानो वैष्णवीं लोकैषवादयन्ता भाव्यायनाय विद्महे कन्याकुमारी देवहि तन्नो हृदे प्रचोदयात्। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चण्डिकारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सुवर्णदिव्यमहामन्त्रपुष्पाञ्जलिं समर्पयामि। प्रदक्षिణ చేసుకోండి। మూడు మార్లు మీ చుట్టూ మీరు ప్రదక్షిణ చేసుకోండి। యాని यानि यानि च पापानि धर्मान् दर्शानि च तानि तानि प्रदक्षन्ते प्रदक्षिणं पदे पदे पापोऽहं पापधर्माणां पापात्मा पापसम्भव त्राहिमां कृपयाते वशरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर रक्ष रक्ष परमेश्वरे रक्ष रक्ष गंगा प्रवराम्बा समेत मल्लिकार्जुन स्वामिने नमः। आत्मप्रदक्षिण नमस्कारान् समर्पयामि। नमस्करोमि नमस्करोमि नमस्करोमि। अंदर కూడా భూమిని తాకి దండం పెట్టుకోండి। పురసా శిరసా కృష్టియా మనసా వదనానదా పద్భ్యాం కరుణాభ్యాం ప్రణౌ సాష్టాంగముచ్యతే శరణపూర్వక నమస్కారాन् సమర్పయామి। నమస్కరోమి నమస్కరోమి నమస్కరోమి।